ஆன்மீகம் ஆனந்தம் சேனலுக்கு உங்களை அன்போடு வரவேற்கிறேன். வால்மீகி ராமாயணத்தில் பெருமை மிகுந்த சுந்தரகாண்டத்தை படிப்பதும் கேட்பதும் சொல்வதும் அளப்பரிய பலன்களை தரக்கூடியது. இந்த சுந்தரகாண்டத்தில் 2வது சர்க்கத்தின் ஸ்லோகங்களை இந்த பதிவில் நாம் பார்க்கலாம். ஸ்ரீ குருப்யோ நமः. அத சுந்தரகாண்டः द्वितीयः सर्गः. रात्रौ लङ्का प्रवेशः. ससागरमनादृश्यम् अतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्थो ददर्शः. ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्थितस्तत्र बभौ पुष्पमयो यतां योजनानां शतं श्रीमां स्थित्वाभ्युत्तमविक्रमः. अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति. शतान्यहं योजनानां क्रमेयं सुबहून्यपि. किं पुनः सागरस्यान्तं संख्यातं शतयोजनं. स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः. जगाम वेगवान् लङ्कां लङ्घयित्वा महोदधिं. शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगाम नगवन्ति च. शैलांश्च तरुभिश्चन्नान् वनराजीश्च पुष्पिताः. अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः. स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च. स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः. सरलान् कर्णिकारांश्च कर्जूरांश्च सुपुष्पितान्. प्रियालान् मुचुलिन्दांश्च कुटजान् कीटकानपि. प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छदांस्तथा. हसनान् कोविदारांश्च करवीरांश्च पुष्पितान्. पुष्पभारनिबद्धांश्च तथा मुकुलितानपि. पादपान् विहगाकीर्णान् पवनाधूतमस्तकान्. हंसकारण्डवाकीर्णां वापि पद्मोत्पलायुताः. आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान्. सन्ततान् विविधैर्वृक्षैः सर्वर्तुप्पलपुष्पितैः. उद्यानानि च रम्यानि ददर्श कपिकुञ्जरः. समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां. परिकाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां. सीतापहरणात्तेन रावणेन सुरक्षितां. समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः. काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं. गृहैश्च ग्रहसङ्काशैः शारदाम्बुदसन्निभैः. पाण्डराभिः प्रतोलीभिः उच्चाभिरभिसंवृताम्. अट्टालकशताकीर्णां पताकाध्वजमालिनीम्. तोरणैः काञ्चनैर्दीप्तां लता पङ्क्तिविचित्रितैः. ददर्श हनुमान् लङ्कां दिवि देवपुरीमिव. गिरिमूर्ध्नि स्थितां लङ्कां पाण्डरैर्भवनैः शुभैः. स ददर्श कपिः श्रीमान् पुरमाकाशगम्यतां. पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा. प्लवमानामिवाकाशे ददर्श हनुमान् पुरीं. वप्रप्राकारजगनां विपुलां भुवनाम्बरां. शतघ्निशूलकेशान्ताम् अट्टालकवतंसकां. मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा. द्वारमुत्तरमासाद्य चिन्तयामास वानरः. कैलासनिलयप्रख्य
मालिकन्तमिवाम्बरं दीयमानमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युषितां पुरां दंश्रिभिर्बहुभिः शूरैः शूलपट्टिशपानिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च समीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्नामेव हि गतिर्वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्यां बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गतां लक्ष्यालक्ष्येन रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनूमांश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं रहिते जनकात्मजां भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विक्लवं धूतमासाद्य तमः सूर्योदये यताम् अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न भवेद्वृताम् मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चिद् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामभिगमिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां
विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः पृषदं शकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् स्तूर्णमुत्लुत्य वीर्यवान् प्रविवेश पुरीं रम्यां सुविभक्तमहापतां प्रसादमालाविततां स्तम्भैः काञ्चनराजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमां सप्तभौमाष्टभौमैश्च सददर्श महापुरीं तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः तलैः शुशुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्यात्मद्भुताकारां दृष्ट्वा लङ्कां महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः सपाण्डरोद्विद्धविमानमालिनीं महार्घजाम्बूनदजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् स्तारागणैर्मध्ये गतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठतेनैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स कपिप्रवीरः पोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः। हरिः ओम्। जानकीकान्तस्मरणं जय जय राम राम। हनुमत भगवान की जय। हरिः ओम्। श्री गुरुभ्यो नमः। हरिः ஓம். சுந்தரகாண்டத்தின் 2வது சர்க்கத்தில் உள்ள ஸ்லோகங்கள் முழுவதையும் இந்த பதிவில் நாம் தெரிந்து கொண்டோம். இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காம நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையை பிறக்கட்டும். நன்றி, வணக்கம்.